ईपीजी पाठशालायां सर्वेषां भवतां स्वागतम्। अहं प्रभाकर प्रसादः श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे सर्वदर्शन विभागे सहायक आचार्यपदे कार्यरतः। इदानीं मानमेयोदयस्य शब्दोपमानप्रमाणयोः विवेचनं क्रियते। तत्र प्रत्यक्षानुमानयोः निरूपणानन्तरं शब्दप्रमाणनिरूपणं मीमांसादर्शने क्रियते। तार्किकैस्तु प्रत्यक्षानुमानयोः निरूपणानन्तरम् उपमानप्रमाणस्य निरूपणं कुर्वन्ति। अत्र विचार्यते किमर्थं मीमांसकैः प्रत्यक्षानुमानयोः निरूपणानन्तरं शब्दप्रमाणस्यैव निरूपणं क्रियते, न तु तार्किकक्रमः आश्रयेते इति। अत्र एवं वक्तुं शक्यते, मीमांसकानाम् उपमानप्रमाणस्य स्वीकारः अतिदेशवाक्यानां निर्णयार्थम्, अर्थात् प्रकृतिविकृतिभावनिर्णयः उपमानप्रमाणस्य प्रयोजनमिति स्वीक्रियते। तत्र अतिदेशवाक्यानां विचारः उत्तरषट्के क्रियते। पूर्वषट्के तावत् उपदेशविचारः क्रियते। तत्र प्रकृतियागानां निरूपणं कृतम्। उत्तरषट्के तावत् विकृतियागानां स्वरूपं विचार्यते। तदर्थं प्रकृतिवद्विकृतिः कर्तव्या इति अतिदेशविचारः क्रियते। अतः उपदेशशास्त्रस्य प्रकृतिशास्त्रस्य प्रकृतिनिरूपणस्य प्रारम्भे पूर्वषट्के उक्तत्वात् प्रथमं शब्दप्रमाणं निरूप्य तदनन्तरम् उपमानप्रमाणं निरूप्यते। उपमानप्रमाणं शब्दप्रमाणं प्रमाणद्वयञ्च तार्किकैरपि स्वीक्रियते, नैयायिकैः एवं मीमांसकैरपि, परन्तु अनयोः स्वरूपे कश्चन भेदः अस्ति। पूर्वं तावत् न्यायदर्शनसम्मतं शाब्दप्रमाणं निरूप्यते। न्यायदर्शने पदज्ञानं तु करणं द्वारं तत्र पदार्थधीः शाब्दबोधः फलं तत्र शक्तिधिः सहकारिणी इति पदैः पदार्थबोधनद्वारा वाक्यार्थज्ञानं भवति इति स्वीक्रियते। अस्मिन् विषये मीमांसकानामपि सम्मतिरस्त्येव, परन्तु पदैः अवगतैः पदार्थैः वाक्यार्थबोधः लक्षणया भवति इति मीमांसकानां भाट्टप्रस्थानस्य विशेषः। एतद् भवद्भिः ज्ञातमेव। मीमांसाप्रस्थानं भाट्टप्रस्थानं गुरुप्रस्थानमिति द्वेधा विभक्तं। तत्र शाभरभाष्ये शास्त्रं शब्दविज्ञानाद् यद् असन्निकृष्टार्थे विज्ञानम् इत्यस्ति। तदाधारीकृत्य प्राभाकराः शास्त्रमिति उक्तत्वात् शास्त्रमेव प्रमाणं, लोके शब्दानां पृथक् प्रामाण्यं नास्ति, अनुमानविधेयैव प्रामाण्यम् इति वदन्ति। भाट्टास्तु अत्र शास्त्रस्य प्रकृतत्वात् उक्तं, न तु शास्त्रमेव प्रमाणमिति। अन्यथा शक्तिग्रह एव न स्यात्। यतः शब्दानां शक्तिग्रहः व्यवहारादेव भवति, व्यवहारश्च लोके दृष्ट्वैव भवति। अतः शक्तिग्रहस्य लोके भवति इति मत्वा अत्र शास्त्रपदं प्रकृतत्वादुक्तं, न तु शास्त्रमेव प्रमाणं, किन्तु शास्त्रात्मकं शब्दप्रमाणं लौकिकमपि शब्दप्रमाणम् इति उभयोरपि प्रामाण्यं स्वीक्रियते। इदानीं क्रमशः शब्दप्रमाणस्य तदनन्तरम् उपमानप्रमाणस्य विवेचनं क्रियते। शब्दप्रमाणलक्षणं मीमांसादर्शने अभिहितान्वयवादः अन्विताभिधानवादः इति वादद्वयं प्रसिद्धं। तत्र भाट्टाः अभिहितान्वयवादिनः, प्राभाकराः अन्विताभिधानवादिनः। विज्ञातेभ्यः पदेभ्यः पदार्थस्मरणद्वारा यद् असन्निकृष्टार्थे ज्ञानं तत्शाब्दम् अर्थात् शाब्दी प्रमा। एतत् शाब्दलक्षणं तार्किकादिसाधारणम्। उक्तं च कारिकावल्यां पदज्ञानं तु करणं द्वारं तत्र पदार्थधीः शाब्दबोधः फलं तत्र शक्तिधीः सहकारिणी। अत्र मानमेयोदयेऽपि उक्तं, तत्र तावत् पदैर्ज्ञातैः पदार्थस्मरणे कृते
असन्निकृष्टवाक्यार्थज्ञानं शाब्दमितीयते। पदार्थानाम् अन्योन्यान्वयबोधः संसर्गबोध अपरपर्यायः एव वाक्यार्थबोधः। अतः पदपदार्थयोः सम्बन्धबोधः अर्थात् घटपदं कम्बुग्रीवादिमदर्थं बोधयति इति यो जानाति स एव घटपदयुक्तवाक्यस्य अर्थं जानाति इति सर्वानुभवसिद्धत्वात् घटपदस्य अयमेव अर्थः इति कथं निर्णयति। घटपदस्य घटार्थबोधने शक्ति इति यज्ञानं शक्तिग्रह अपरपर्यायात्मकं कथं भवति आदौ मानवीयोदये विवेचितं। तथा हि बालः गामानेह पुत्रस्ते जातः इत्यादि वाक्यश्रवणसमनन्तरं कस्यचित् आनेनादिकार्य प्रवृत्तिं हर्षादिकं वा ज्ञात्वा तयोः आनेनादिकार्यस्य हर्षादिकस्य च बुद्धिपूर्वकत्वात् गामानेय इत्यादि वाक्यस्य तद्बोधने तात्पर्यमिति मन्यते। पुनः गान्नय अश्वमानेय इत्यादि वाक्यान्तरेषु पदान्तरस्य ग्रहणं पदान्तरस्य त्यागः इत्यावापोद्वापौ दृष्ट्वा गवादिपदानां गवाद्यर्थेषु सामर्थ्यं जानाति। एवं व्यवहारतः घटादिपदस्य शक्तिग्रहे ज्ञाते वाक्येन पदार्थयोः संसर्गबोधः भवति। अतः वाक्यश्रवणे प्रथमं पदार्थबोधः तदनु वाक्यार्थबोधः गृहीतशक्तिकस्य पुरुषस्य भवति। अभीतान्वयवादः अन्विताविधानवाद इति मतद्वयं। वाक्यै पदैः पदार्थबोधनं शब्दशक्तिजन्यत्वात् अभिधानमेवेति पार्थसारथिमिश्रप्रभृतयो वदन्ति। पदं संस्कारोद्बोधनद्वारेणैव पदार्थबोधं जनयतीति वाक्ये पदजन्यपदार्थज्ञानं स्मरणमेवेति चिदानन्दादयो वदन्ति। अत्र वाक्ये पदार्थाः संसर्गमर्यादे एव वाक्यार्थं बोधयन्ति इति तार्किकाः। पदार्थाः लक्षणे एव वाक्यार्थं बोधयन्ति इति भाट्टाः। पदानामेव अन्वितार्थबोधकत्वं न पदार्थानामिति प्राभाकराः। अत्र तार्किकाणां पक्षः पदानां संहत्यकारित्वम् असंकीर्णार्थत्वं चेति प्रतिपादयति। उक्तञ्च अभिधात्री मता शक्तिः पदानां स्वार्थनिष्ठया तेषां तात्पर्यशक्तिस्थो संसर्गावगमादवधिः। भाट्टानां मतं पदैः अभिहिताः पदार्थाः लक्षणया वाक्यार्थं बोधयन्ति। उक्तं नैमुञ्चन्ति सामर्थ्यं वाक्यार्थेऽपि पदानिनः वाक्यार्थो लक्ष्यमाणो हि सर्वत्रैवेति न स्थितिः अयमेव अभिहितान्वयवादः इत्युच्यते। अयं पक्षः ग्रन्थकाराणां सिद्धान्तपक्षः। प्राभाकराणां मतं पदानामेव वाक्यार्थबोधकत्वं स्वीकरोति। अयमेव पक्षः अन्विताविधानवादः इत्युच्यते। उक्तञ्च पदानामेव यन्नाम संसृष्टस्वार्थबोधनम् अन्वितस्याभिधानं तत् संगिरन्ते विपश्चितः। वाक्यार्थबोधे सहकारिकारणानि। गौरश्वः अग्निना सिञ्चति इत्येवं यथा कथञ्चित् पदानां प्रयोगे वाक्यार्थबोधो न भवति इति सर्वेषां प्रत्यक्षम्। अतः वाक्यार्थबोधे कारणान्तराणि स्वीकर्तव्यानि भवन्ति। अत्र ग्रन्थकारैः त्रीणि कारणानि स्वीकृतानि। तानि आकाङ्क्षा योग्यता सन्निधिः। उक्तं ग्रन्थकारैः अत्र आकाङ्क्षा च योग्यत्वं सन्निधिश्चेति तत्त्रयं वाक्यार्थावगमे सर्वैः कारणत्वेन कल्प्यते। आकाङ्क्षा पदार्थानां परस्परजिज्ञासाविषयत्वयोग्यत्वम् आकाङ्क्षा। क्रियाश्रवणे कारकस्य कारकश्रवणे क्रियायाः जिज्ञासा भवति। अतः घटमाने इत्यादि वाक्यानां परस्पर आकाङ्क्षायुक्तत्वात् प्रामाण्यं। गौरश्वः पुरुषो अस्ति इत्यादौ तु आकाङ्क्षारहितत्वात् वाक्यार्थबोधो न भवति। योग्यता संसर्गाबाधः योग्यता। जलेन सिञ्चति इत्यादौ जलसेचनयोः संसर्गे बाधाभावात् योग्यता अस्ति इति वाक्यार्थबोधो भवति। अग्निना सिञ्चति इत्यादौ तु परस्परसंसर्गस्य बाधा न योग्यता, अतः तत्र वाक्यार्थबोधो न भवति। सन्निधिः अव्यवधानेन फलजन्यपदार्थोपस्थितिः सन्निधिः। यत्र अश्वस्य गोश्च उपस्थितिरस्ति तत्र गाम्भदाना इत्युक्तौ अश्वस्य वाक्यार्थे अन्वयवारणार्थं पदजन्येति विशेषणं लक्षणे दत्तम्। अतः शब्दप्रतिपन्नानामेव अन्वयः इति नियमः सिद्धः। प्राभाकरास्तु बुद्धिसन्निधिमात्रेण सन्निधिं मन्यन्ते। भिन्नकालोच्चरितयोः गाम्भदान इति पदयोः परस्परान्वयो न दृश्यते, अतः लक्षणे अव्यवधानेन इत्युक्तम्। तार्किकाः तात्पर्यज्ञानस्यापि वाक्यार्थबोधे कारणत्वम् इच्छन्ति। ग्रन्थे तु अत्र वाक्यार्थबोधे तात्पर्यज्ञानं न कारणं, यतः तात्पर्यज्ञानस्य कारणत्वे अग्निना सिञ्चति इत्यादावपि तात्पर्यज्ञानाभावादेव अनन्वयः इति योग्यत्वादीनां वाक्यार्थबोधे कारणत्वं न स्यात्। किञ्च तात्पर्यज्ञानं वाक्यार्थबोधानन्तरमेव
प्रकरणादिना ज्ञातुं शक्यते। यथा सैन्धवमानया अस्य वाक्यस्य अर्थद्वयं भवितुमर्हति। अश्वमानया लवणमानयति। सैन्धवपदस्य अश्वलवणे उभयसाधारणत्वात् तत्र भोजनकालश्चेत् लवणमानयेत्यर्थः, यात्राकालश्चेत् अश्वमानयेत्यर्थः। अतः वाक्यार्थबोधे एव तात्पर्यज्ञानस्य कारणत्वस्वीकारे वाक्यार्थबोधं प्रति तात्पर्यज्ञानं कारणं, तात्पर्यबोधं प्रति वाक्यार्थज्ञानं कारणमिति अन्योन्याशयः स्यात्। अतः वाक्यार्थबोधे तात्पर्यज्ञानं न कारणं। किन्तु अत्र अयमेव वाक्यार्थ इति निश्चयार्थं तात्पर्यज्ञानं कारणमिति तु इष्यते एव। उक्तञ्च तस्मादन्वयसिद्धो तात्पर्यन्न स्वयं कश्चिदेतुः सामग्र्यन्तरभावे नियमार्थं त्वर्थ्यते पुनस्तदपि। तदेवं ग्रन्थकारमतेन वाक्यार्थज्ञाने आकाङ्क्षा, योग्यता, सन्निधिति त्रीण्येव कारणानि स्वीकृतानि इति उक्तम्। शाब्दभेदाः। असन्निकृष्टवाक्यार्थज्ञानं शाब्दमिति शाब्दप्रमायाः लक्षणं पूर्वत्र उक्तम्। अत्र असन्निकृष्टपदेन अनुवादानां बाधितार्थानां च वाक्यानाम् अप्रामाण्यम् उक्तं भवति। उक्तं च भट्टाचार्यैः असन्निकृष्टवाचा च द्वयमत्र जिहासितं ताद्रूपेण परिश्चित्तिस्तद्विपर्ययतोऽपि वा। शाब्दमेव ज्ञानम् आगम इत्यपि कथ्यते। इदं शाब्दं द्विविधं, पौरुषेयम् अपौरुषेयं च। आप्तवचः पौरुषेयमिति, वेदवचस्तु अपौरुषेयमिति। वेदस्तु न पुरुषप्रणीतः वेदाध्ययनपरम्परायाः अनादित्वात्। वेदस्याध्ययनं सर्वं गुरुवध्ययनपूर्वकं वेदाध्ययनसामान्याद् अधुनाध्ययनं यथा। वेदवाक्यानि अपौरुषेयाणि सम्प्रदाय अविच्छेदे सति अस्मर्यमाणकर्तृकत्वात् यन्नैवं तन्नैवं यथा लौकिकं वाक्यमिति अनुमानेनापि वेदस्य अपौरुषेयत्वं सिद्ध्यति। वाचा विरूपनित्यया इति श्रुतिरपि वेदस्य नित्यत्वम् अर्थात् अपौरुषेयत्वं प्रतिपादयति। अस्मिन् विषये वेदः अपौरुषेयः नित्यश्चेत्यत्र प्राभाकरप्रस्थानस्यापि मतं समानमेव। किन्तु लौकिकवचसां कथं प्रामाण्यमित्यत्र प्राभाकराणां मतं भाट्टप्रस्थानस्य मतं नानुसरति। तेषां प्राभाकराणाम् अयमाशयः। पुरुषवचनानि वक्तृभिप्राय अनुमापकान्येव न स्वयं वाक्यार्थं बोधयन्ति। नद्याः तीरे पञ्चफलानि सन्ति इत्यादि वाक्येषु वञ्चकोक्तेषु व्यभिचारदर्शनाद् यावद् अनेन वक्त्रा अमुमर्थम् अवबुध्यैव वाक्यं प्रयुक्तमिति न निश्चीयते तावदस्य प्रामाण्यं वक्तुं न शक्यते। अतः वाक्याद् वक्तृधीः अनुमातव्या इति नास्ति पौरुषेयवचसां वक्तृबुद्ध्यनुमानमन्तरा प्रामाण्यम्। अनुमानम् इत्थम्। एतानि पदानि एतेषां पदार्थानां संसर्गम् अवबुध्यैव प्रयुक्तानि। आप्तप्रणीतपदत्वात् गामानेति पदवत्। एवं वक्तुः पदार्थसंसर्गज्ञानस्य अनुमानेन पदार्थसंसर्गरूपं वाक्यार्थमपि श्रोता जानाति। वक्ता च प्रमाणान्तरेण सिद्धमेव अर्थम् अर्थात् प्रत्यक्षादिना नद्यास्तीरे पञ्चफलानि सन्ति इति ज्ञात्वा तमर्थं शब्देन अनुवदति। श्रोता तु अनुमानेन आप्तोक्तपदेषु पदार्थसंसर्गविषयकविचारशङ्कायां निवृत्तौ सत्यां शब्दः तस्य अर्थस्य अनुवादः इति जानाति। अतः पौरुषेयवचसाम् अनुवादकतैवेति लौकिकं शाब्दं न प्रमाणम्। उक्तञ्च एवं व्यभिचारभये गलिते वाक्यार्थनिर्णये जाते पुनरभिधत्ते शब्दोऽपि अनुवादतेति तस्य राद्धान्तः। अत्र मानवयोदये मतस्यास्य निराकरणम् एवं क्रियते। व्यभिचारशङ्कया पौरुषेयवचसाम् अनुवादकत्वे स्वीकारे प्रत्यक्षज्ञानेपि व्यभिचारस्य बाहुल्यस्य दर्शनात् प्रत्यक्षमपि प्रमाणं न स्यात्। अतः लौकिकमपि शाब्दं प्रत्यक्षवत् प्रमाणमेवेति। उक्तञ्च व्यभिचारविशङ्कामप्यनादृत्येन्द्रियादिवत् समर्थम् अभिधातुं किं समर्था न पदावली। तदित्थं भाट्टमतेन पौरुषेयापौरुषेयभेदेन शाब्दस्य द्वैविध्यम् उक्तम्। इदानीं वैदिकवाक्यानां विवेचनं क्रियते। अपौरुषेयं वाक्यं वेद इति वेदस्य अपौरुषेयत्वप्रतिपादनेन उपरि वेदस्य सामान्यलक्षणम् उक्तमेव। तानि च अपौरुषेयवेदवाक्यानि विधिमन्त्रनामधेयनिषेधार्थवादभेदेन पञ्चविधानि। तेषां स्वरूपम् अत्रोच्यते। विधिः अप्राप्तार्थबोधको विधिः। यथा अग्निहोत्रं जुहुयात् स्वर्गकामः इति। अत्र अग्निहोत्रशब्दः कर्मनामधेयं। तस्य च होमे धात्वर्थे अभेदेन अन्वयः। धात्वर्थस्य होमरूपस्य कर्मणः
प्रत्ययार्थभावनायाम् अर्थः जुहुयादित्यत्र धात्वर्थः होमः प्रत्ययार्थः भावयेदिति भावनेति खण्डद्वयं स्वीक्रियते। तत्र भावनायां धात्वर्थः करणत्वेन अन्वयति इति नियमात् अग्निहोत्रहोमेन भावयेदिति करणत्वेन अन्वयः। भावना च उत्पत्त्यनुकूलः व्यापारः। सा च भावना अंशस्य विशिष्टा किं भावयेत् केन भावयेत् कथं भावयेदिति। किं भावयेत्याकाङ्क्षायां प्रकृतवाक्ये स्वर्गस्य कर्मत्वेन अन्वयः। तथा च अग्निहोत्रहोमेन स्वर्गम् इष्टं भावयेति वाक्यार्थः सम्पद्यते। सर्वत्र उद्देश्य विधेयभावो हि वाक्यार्थः। अतः वाक्येन अनेन प्रमाणान्तरेण प्रत्यक्षादिना अप्राप्तो होमः स्वर्गमुद्दिश्य विधीयते। तेन प्रयोजनवदर्थविधानेन अर्थवान् अयं विधिः। दध्ना जुह्यात् इत्यत्र तु होमस्य वाक्यान्तरेण प्राप्तत्वात् होमस्य विधानं न क्रियते, अपि तु प्राप्तं होममुद्दिश्य दधिरूपो गुणो विधीयते। अतः अत्र होम एव प्रत्ययार्थभावनायां कर्मत्वेन अन्वयति। दध्ना होमं सम्पादयेदिति वाक्यार्थः सम्पद्यते। अत्रापि अप्राप्तस्य गुणस्य विधानेन अर्थवान् विधिः। सोमेन यजेत इत्यत्र तु यागगुणयोः वचनान्तरेण अप्राप्तत्वात् यागो विधीयते गुणोपि विधीयते इति सोमविशिष्टयागस्य विधानं भवति। उभयविधाने च वाक्यभेदः स्यादिति वाक्यभेददोषनिवारणार्थं सोमपदे मत्वर्थलक्षणाम् आश्रित्य सोमवता यागेन इष्टं भावेति विशिष्टस्य विधानं स्वीक्रियते। तथा च अत्रापि अप्राप्तस्य गुणविशिष्टयागस्य विधानेन अर्थवान् विधिः। एवं विधिः सर्वत्र प्रयोजनवन्तम् अप्राप्तम् अर्थं विधत्ते इति युक्तं। विधिश्चतुर्विधः: उत्पत्तिविधिः, विनियोगविधिः, प्रयोगविधिः, अधिकारविधिश्चेति। उत्पत्तिविधिः कर्मस्वरूपमात्रबोधको विधिः उत्पत्तिविधिः। यथा अग्निहोत्रं जुहोति इति वाक्यम्। अत्र हि वाक्ये कर्मफलयोः अङ्गप्रधानयोर्वा सम्बन्धः न विधीयते, अपि तु कर्म एव विधीयते। उत्पत्तिविधौ कर्म प्रत्ययवाच्यभावनायां करणत्वेनैव अन्वयति इति नियमः स्वीक्रियते। तेन अग्निहोत्रहोमेन इष्टं भावेति वाक्यार्थः सम्पद्यते। किं तदिष्टम् इति आकाङ्क्षायां फलसम्बन्धो अधिकारविधिना विधीयते। विनियोगविधिः अङ्गप्रधानसम्बन्धबोधको विधिः विनियोगविधिः। यथा दध्ना जुहोति इति वाक्यम्। अत्र अङ्गस्य दध्नः प्रधानेन होमेन सह सम्बन्धो विधीयते। दध्ना होमं भावयेति दधिहोमार्थे विनियुक्तम्। अङ्गप्रधानयोः सम्बन्धे विनियोगः। अस्य विधेः सहकारीभूतानि षट्प्रमाणानि सन्ति। तानि श्रुतिः, लिङ्गं, वाक्यं, प्रकरणं, स्थानं, समाख्या। तत्र निरपेक्षोरवः श्रुतिः, अर्थात् कस्यचित् क्वचिद् विनियोगे लिङ्गादिप्रमाणपञ्चकमध्ये किमपि नापेक्षते यः शब्दः सः श्रुतिप्रमाणमित्युच्यते। यथा दधना जुहोति इत्यत्र दधिप्रातिपदिकोत्तर तृतीया विभक्तिः दध्नः होमस्य साधनत्वं बोधयति। अतः अत्र तृतीया श्रुतिः दध्नः होमसाधनत्वे प्रमाणम् इत्युच्यते। विनियोगविधिः विनियोगविधानार्थं त्रिविधं शब्दम् अपेक्षते। विधिबोधकशब्दः, विनियोगबोधकशब्दः, विनियोगसम्बन्धिबोधकशब्दः इति। दध्ना जुहोति इति प्रकृतवाक्ये शक्तं पदमिति लक्षणलक्षितं पदचतुष्टयम् अस्ति। दधि इति प्रकृतिभागः, तदुत्तरः तृतीया प्रत्ययः, हू धातुः, तदुत्तर आख्यातप्रत्ययश्च। तत्र विध्यात्मकः आख्यातप्रत्ययः विधिबोधकः, तृतीया प्रत्ययः विनियोगबोधकः शब्दः। विनियोगो नाम सम्बन्धः, अङ्गप्रधानयोः सम्बन्धः इति पूर्वमेव उक्तं। दधि शब्दः हू धातुश्च विनियोगसम्बन्धिबोधकौ शब्दौ। यस्य अङ्गस्य यत्र प्रधाने विनियोगः तौ द्वौ विनियोगप्रतियोगी अनियोगिनौ विनियोगसम्बन्धिनौ। दध्नः होमे अत्र विनियोगात् दधि विनियोगप्रतियोगी भवति, होमश्च विनियोगानुयोगी भवति। दधि प्रतियोगिक होमानुयोगिक विनियोगो वाक्येन अनेन विधीयते। अत्र विनियोगबोधकशब्दः तृतीया प्रत्ययादिरूपः विनियोक्तृश्रुतिरित्युच्यते। विधिबोधकशब्दः आख्यातप्रत्ययादिरूपः विधातृश्रुतिरित्युच्यते। विनियोगसम्बन्धिबोधकः शब्दः दध्यादिप्रकृतिरूपः अभिधातृश्रुति इत्युच्यते। विनियोगविधेः त्रिविधशब्दसापेक्षत्वात्
तदनुसारेण श्रुतेः त्रैविध्यं स्वीकृतम्। उक्तञ्च वार्तिककारैः अभिधात्री श्रुतिः काचिद् विनियोक्त्यपरा तथा विधात्री च तृतीयोक्ता प्रयोगो यन्निबन्धनः। अत्र यद्यपि विधात्री लिङ्गादिप्रत्ययरूपा श्रुतिरपि विध्यभिधायकत्वात् अभिधात्री भवत्येव, एवं विनियोक्त्री श्रुतिरपि तृतीया प्रत्ययादिरूपा सम्बन्धाभिधायकत्वात् अभिधात्री भवत्येव, तथापि विधान संबंधबोधन प्रकृत्यर्थ्याभिधान रूप कार्यभेदेन श्रुतेः त्रैविध्यं प्रतिपाद्यते इति न दोषः। लिंगम सामर्थ्यं सर्वभावानां लिंगमित्यभिधीयते इति प्रतिपाददिशा सामर्थ्यरूपलिंगादपि विनियोगः ज्ञाप्यते। यथा बर्हिर्देवसदनं दामे, अयं मंत्रः दर्भाणां छेदनप्रकाशकः। अत्र बर्हि दर्भमुष्टिः, देवसदनं देवस्य स्थानं, दामि दापलवने इत्यस्मात् धातोः छिनद्मि इत्यर्थः। पुरोडाशस्थानभूतं बर्हि छिनद्मि इति वाक्यार्थः सम्पद्यते। अतः दर्भश्छेदनकर्मणि लिंगाद् मन्त्रोऽयं विनियुज्यते। वाक्यं समभिव्याहारो वाक्यं समभिव्याहारो नाम सहोच्चारणं। यत्र साध्यत्वादिबोधिका द्वितीयादिश्रुतिर्नास्ति तत्र केवलं तेषां सहोच्चारणमात्रेण अंगांगिभावो अवगम्यते। एतदेव वाक्यप्रमाणम् इत्युच्यते। तद्यथा यस्य पर्णमयी जुहुर्भवति न स पापं श्लोकं शृणोति इति श्रूयते। यस्य यजमानस्य जुहुः पलाशकाष्ठस्य भवति स यजमानः पापं श्लोकं निन्दावचनम् अपकीर्तिं न प्राप्नोति। अत्र पर्णमयीपदस्य जुहुपदस्य सहोच्चारणं द्वितीयाविभक्त्यादिश्रुतिं विनैव पर्णताया जुह्वाङ्गत्वं बोधयति। पलाशकाष्ठस्य जुहुनिर्माणेन जुह्वा च हविर्धारणद्वारा यद् अपूर्वसाधनं तद्भावेदिति वाक्यार्थः। प्रकरणम् उभयाकाङ्क्षा प्रकरणं। समिधो ययति तनूनुपातं यजति, इडो ययति, बर्हिर्ययति, स्वाहाकारं ययति इति पञ्चवाक्यानि प्रयाजवाक्यानि। दशपूर्णमासाभ्यां स्वर्गकामो ययेत इति च श्रूयते। तत्र प्रयाजवाक्यानां किं भावे इति उपकार्याकाङ्क्षा अस्ति, दशपूर्णमासवाक्यस्य च कथं भावे इति उपकारकाकाङ्क्षा अस्ति। अतः उभयाकाङ्क्षया प्रयाजादीनां दशपूर्णमासाङ्गत्वं सिद्ध्यति। स्थानं देशसामान्यं स्थानं समानदेशपठितयोः अंगांगिभावयोग्ययोः द्वयोः पदार्थयोः समानदेशपठनादेव परस्परम् अंगांगिभावो भवति। एतदेव स्थानप्रमाणम् इत्युच्यते। यथा ऐन्द्राग्नमेकाशकपालं निर्वपेत्, वैश्वानरं द्वादशकपालं निर्वपेत् इत्येवं क्रमविहितेषु यागेषु इन्द्राग्निरोचनादिवः इत्यादीनां मन्त्राणां यथासङ्ख्यं प्रथमस्य प्रथमं द्वितीयस्य द्वितीयम् इत्येवं यो विनियोगः देशसामान्यरूपस्थानादेव भवति। समाख्या यौगिकः शब्दः। यथा होतुः चमसभक्षणाङ्गत्वं होत्रचमसः इति समाख्यया भवति। एवं श्रुत्यादिभिः षड्भिः प्रमाणैः विनियोगविधिना विनियोगो बोध्यते। प्रयोगविधिः प्रयोगप्राशुभावबोधको विधिः प्रयोगविधिः। प्रधानविधिरेव अंगवाक्ये एकवाक्यतामापन्नः क्रमेण अंगानाम् अनुष्ठानं बोधयति। अयं विधिः क्रमनिर्णयार्थं षट्प्रमाणानाम् आश्रयणं करोति। तानि प्रमाणानि श्रुतिः, अर्थः, पाठः, स्थानं, मुख्यं, प्रवृत्तिरिति। अधिकारविधिः फलस्वाम्यबोधको विधिः अधिकारविधिः। फलस्वाम्यञ्च कर्मजन्यफलभोक्तृत्वं। यथा दशपूर्णमासाभ्यां स्वर्गकामो येत विधिना अनेन यागफलयोः सम्बन्धः बोध्यते। फलस्वाम्यं नाम अधिकारः। अधिकारी च अर्थी समर्थो विद्वान् शास्त्रेण अपरियुदस्थो भवति। तदेवं विधिभेदवचनपुरस्सरं विधिवाक्यानां विचारः कृतः। मन्त्रः प्रयोगसमवेतार्थस्मारकाः मन्त्राः। यथा उरुप्रतस्स इति मन्त्रः। अस्य अर्थः भो पुरोडाश त्वम् उरु विपुलता यथा भवति तथा प्रसर इति। पुरोडाशस्य प्रथनलक्षणार्थस्य स्मारकः। अत्र मन्त्रेणैव मन्त्रार्थः स्मर्तव्य इति नियमविधिः स्वीक्रियते। नामधेयं विधेयार्थपरिच्छेदकतया अर्थवन् नामधेयं। यथा उद्भिदायेत पशुकामः इत्यत्र उद्भिद्शब्दः यागनामधेयम्। उद्भिद्यागेन पशुं भावेति वाक्यार्थः सम्पद्यते। निषेधः अनर्थहेतुभूतकर्मणः सकाशात् पुरुषस्य निवृत्तिकरत्वेन अर्थवान्। यथा नकलञ्जं भक्षयेत्
इति निषेधः। निषेधश्च निवर्तनाम्भोदयन् स्वनिवर्तकत्वोपपादनार्थं निषेध्यस्य कलञ्जभक्षणादेः अनर्थहेतुत्वप्रतिपादयन् पुरुषं ततो निवर्तयति। अर्थवादः विधिशेषत्वेन निषेधशेषत्वेन वा अर्थवान्। यथा वायुर्वै खेपिष्ठा देवता इति वाक्यं वायव्यं श्वेतमालभेत इति विधेयस्य वायुदेवताकयागस्य स्थावकत्वेन विधिशेषतया अर्थवद। सोरोदीद्यद् अरोदीत् तद् रुद्रस्य रुद्रत्वम् इति वाक्यं बर्हिषि रजतं न देयम् इति निषेधस्य निषेध्यस्य रजतदानस्य निन्दकतया निषेधशेषतया अर्थवद। तदेवं विधिमन्तनामधेय निषेधार्थवादभेदेन भिन्नानां वेदानां प्रामाण्यम् अर्थवत्वं प्रतिपादितम्। अत्र च सर्वेषां वेदभागानाम् अर्थावबोधनद्वारा कर्मणि उपयोगस्य प्रदर्शनार्थं येन येन प्रकारेण कर्मोपयोगित्वं सम्भवति ते ते प्रकाराः दर्शनीया इति वेदवाक्यानां पञ्चविधत्वम् उक्तम्। वेदवाक्यानाम् उपदेशवाक्यम् अतिदेशवाक्यमिति भेदोऽपि स्वीक्रियते। प्रकृतियागस्य दर्शपूर्णमासादेः प्रकरणे व्रीहीन् प्रोक्ष्यते इत्यादि वाक्यानि श्रुतानि उपदेशवाक्यानि। एवं कर्तव्यम् इत्युपदेशः। विकृतियागे प्रकृतियागाद् अङ्गानाम् अतिदेशः भवति, तद्वत् कर्तव्यम् इति अतिदेशः। प्रकृतिवद्विकृतिः कर्तव्या इति अतिदेशवाक्यम्। एवं वेदवाक्यानां वैविध्यं लेशमात्रमत्र विवेचितम्। यतः अयं ग्रन्थः प्रमाणप्रमेयोः विवेचनार्थं प्रवृत्तः, अतः अत्र लेशमात्रेणैव वेदवाक्यानां वैविध्यं प्रतिपादितम्। इदानीम् उपमानप्रमाणस्य विवेचनं क्रियते। मीमांसादर्शनसम्मतस्य उपमानस्य लक्षणम्। उपमिति कारणम् उपमानमिति उपमानलक्षणं तार्किकादिसमानमेव। उपमितिस्तु दृश्यमानार्थसादृश्यात् स्मर्यमाणार्थगोचरम् असन्निकृष्टसादृश्यज्ञानमिति भाट्टैः स्वीक्रियते। यथा गवये गोसादृश्यदर्शनानन्तरं स्मर्यमाणे गवेसादृश्यज्ञानात् अत्र येन पुरुषेण गौः ज्ञातः तेन क्वचित् अरण्यादौ गवये दृष्टे तत्र गवये गोसादृश्यं ज्ञायते। तेन स्मर्यमाणे असन्निकृष्टे गवेसादृश्यं निश्चीयते। गवयस्थितगोसादृश्यज्ञानं करणम् एतदेव उपमानमित्युच्यते। गवेसादृश्यज्ञानं फलम् उपमितिः इत्युच्यते। उक्तं मानमेवदे गवयस्थितसादृश्यदर्शनं करणं भवेत्, फलं गोगतसादृश्य ज्ञानमित्यवगम्यताम्। गवेदर्शनकाले वने गोगतगवेसादृश्यज्ञानं प्रत्यक्षमिति वक्तुं न शक्यते, गोः असन्निकृष्टत्वात्। अनुमानमित्यपि वक्तुं न शक्यते, गवेसादृश्यस्य विस्पष्टं भासमानत्वात्। यो यद्गतः सादृश्यप्रतियोगी स तेनापि सदृशः यथा करतलान्तरेण। गव्यगतसादृश्यप्रतियोगी च गौः तस्मात् गवयेनापि सदृशः इति सामान्यव्याप्त्या अनुमीयते चेत् अनियतविशेषकं यत्किञ्चित् सादृश्यम् अस्ति इति भासेत। अत्र तु पूर्वदृष्टा गौः गवेसदृशी इति नियतविशेषकं प्रत्यक्षवद् भासते। नेदम् अनुमानं। नेदं शाब्दमपि तादृशशब्दाभावात्। अतः गव्यस्थितगोसादृश्यदर्शनम् अस्य कारणमिति उपमानस्य प्रमाणान्तरत्वं सिद्ध्यते। न्यायदर्शनसम्मतस्य उपमानस्य लक्षणं। गोसदृशो गवयः इति वाक्यं येन श्रुतं तेन क्वचिद् वने गवये साक्षात् दृष्टे सति अयमेव मृगविशेषः गोसदृशः इति प्रत्यभिज्ञायते। तेन अयं गवेशब्दवाच्य इति निश्चीयते। अत्र अयं गवेशब्दवाच्यः अर्थात् अयं गवेशब्दस्य अर्थः इति यदिदं संगतिग्रहणं तदेव उपमितिः इत्युच्यते। तत्करणञ्च अतिदेशवाक्यार्थप्रत्यभिज्ञानम् उपमानम् इत्युच्यते। गव्यं दृष्ट्वा अयमेव गवेशब्दवाच्य इति यो निश्चयः स पूर्वं गोसदृशो गवय इति वाक्यश्रवणकाले न भवितुम् अर्हति। तत्काले गवेशब्दवाच्यस्य मृगविशेषस्य असन्निहितत्वात् अज्ञानाच्च। अतः शब्दप्रमाणेन इदं कृतार्थं न भवति। अनुमानमत्रप्रमाणमित्युच्यते चेत् एवं वक्तव्यं भवति, गोसदृशो गवय इति वाक्यात् गोसदृशो मृगविशेषे गवेशब्दः प्रयुज्यते इति ज्ञातं। तेन प्रत्यक्षविषयीभूते मृगे गवेशब्दो अस्य वाचकः
लक्षणादीनि विना अत्र प्रयुज्यमानत्वात् यथा गोर्गोशब्दः इत्यनुमानेन संगतिग्रहणं भवति इति। परन्तु वाक्याद् अर्थाद् अतिदेशवाक्याद् गोसदृशे मृगे गवेशब्दः प्रयुज्यते इति ज्ञातं। लक्षणाद्यभावस्तु अयं गवेशब्दवाच्य इति निश्चयात् पूर्वं न ज्ञातः। अतः तदर्थम् अतिदेशवाक्यार्थप्रत्यभिज्ञानम् उपमानं प्रमाणान्तरमिति स्वीकार्यमेव। यथा गोसदृशो गव्य इति साधर्म्याद् उपमानं भवति, तथैव गव्यादिवद्विशपः तुरंगो न भवति वैधर्म्यादपि उपमानं भवति। देशान्तरे एकशपं पशुं दृष्ट्वा अयं तुरंग इति निश्चयो भवति। एवं दीर्घग्रीवः प्रलम्बोष्टः कण्टकाशीक्रमेलकः धर्ममात्रादपि उपमानं सिद्ध्यति। एतल्लक्षणकपशुं दृष्ट्वा क्रमेलको अयम् इति निर्णयः कर्तुं शक्यते। तदित्थं साधर्म्य वैधर्म्य धर्ममात्रभेदेन त्रेधा अतिदेशवाक्यानि भवन्ति इति उपमानं त्रिविधं भवति। उक्तञ्च अत्र अतिदेशवाक्यार्थः त्रिविधः परिगृह्यते, साधर्म्यं धर्ममात्रञ्च वैधर्म्यञ्चेति भेदतः। तदेवं न्यायमते अतिदेशवाक्यार्थः शाब्दबोधः करणम्, अतिदेशवाक्यार्थस्मरणं व्यापारः, साधस्य विशिष्टपिण्डदर्शनं सहकारी, शक्तिदीः फलम् इति उपमानप्रपञ्चः निरूपितः। अत्र ग्रन्थकारैः भाट्टमतरीत्या न्यायमतमिदं निराकृतं। गोसदृशो गव्य इति अतिदेशवाक्यस्यैव गवेशब्दस्य वाच्यार्थप्रदर्शने तात्पर्यम्। अतः प्रत्यक्षानुगृहीतेन शाब्देनैव शक्तिनिश्चयो भवति इति तदर्थं प्रमाणान्तरं न गवेषणीयम्। गोसदृशो गव्य इति वाक्यश्रवणेऽपि गव्यः कः इति जिज्ञासायाः गवेशब्दार्थज्ञाने एव पर्यवसानात् शक्तिनिश्चयपर्यन्तं वाक्यस्यैव व्यापार इति स्वीक्रियते। यथा नवकम्बलो वणिज् इति वाक्यश्रवणानन्तरं विपणिं गतः नवसु कम्बलेषु वणिजि दृश्यमानेषु संख्याविशेषे तात्पर्यं निश्चित्य वाक्यार्थम् अवगच्छते। तस्मात् प्रत्यक्षानुगृहीतशाब्दसाध्यमेव संगतिग्रहणमिति न्यायमते उपमाफलवर्णनं न युक्तम्। उक्तञ्च तदिदं दुर्मतं हेयं यतः सम्बन्धधीर्यं प्रत्यक्षानुगृहीतेन शाब्देनैवोपजायते। किञ्च उपमानपदं सादस्यस्य वाचकमिति प्रसिद्धेः वैधर्म्यबोधकतिदेशवाक्यार्थः धर्ममात्रबोधकतिदेशवाक्यार्थश्च ग्रन्थकारेण न स्वीक्रियते। मीमांसकानाम् उपमानप्रमाणस्य प्रयोजनं दृश्यमानार्थसादृश्यात् स्मर्यमाणार्थगोचरम् असन्निकृष्टसादस्य ज्ञानम् उपमितिः इति मीमांसकानां मतम् उक्तम्। अस्य प्रयोजनञ्च अयं यागः कस्य यागस्य विकृतियागः इति ज्ञानं, तेन च प्रकृतिवद्विकृतिः कर्तव्या इति अतिदेशमनुसृत्य विकृतियागस्य अपेक्षिताङ्गानां प्रकृतियागप्रकरणेन ग्रहणं, तैश्च अङ्गैः विकृतियागस्य अनुष्ठानं। वैदिकं कर्म चतुर्विधं दृश्यते, केवलप्रकृतिरूपं, केवलविकृतिरूपम्, उभयरूपम्, अनुभयरूपं च। आद्यं यथा दर्शपूर्णमासादि तत्र उपदिष्टानां केषाञ्चिदङ्गानां कर्मान्तरे शौर्ययागादौ अतिदेशेन गृह्यमाणत्वात् तस्य प्रकृतित्वम्। अन्यत्र कर्मान्तरे उपदिष्टस्य कस्यापि अतिदेशेन तत्र अगृह्यमाणत्वात् तस्य न विकृतित्वम्। केवलविकृतिरूपं विश्वसृजामयनादि, अग्निशोमीयपश्वादिकम् उभयरूपं कर्म, अनुभयरूपं कर्म ग्रहमेदीयादिकं। तत्र दर्शपूर्णमासयागः सर्वेषाम् इष्टियागानां प्रकृतिः। इष्टिर्नाम पुरोडाशद्रव्यकः यागः, यागश्च देवतोद्देशेन द्रव्यत्यागः। वेदे च दर्शपूर्णमासाख्यं कर्म पूर्वं पठितं, शौर्ययागश्च काम्यष्टिप्रकरणे पठितः। शौर्यं चरुं निर्वपेद् ब्रह्मवर्चसकामः इति पूर्वं दर्शपूर्णमासकर्मपठनावसरे अग्निदेवताकः ओषधद्रव्यकः यागः पठितः। अतः पूर्वं येन आग्नेययागः दर्शपूर्णमासान्तर्गतः ज्ञातः, तेन शौर्येष्टिप्रकरणपठनावसरे ओषधद्रव्यकत्वेन एकदेवताकत्वेन च सादृश्यात् आग्नेययागः स्मर्यते। एतत् शौर्ययागसदृशः आग्नेययागः। तेन अतिदेशवाक्यकल्पनं क्रियते। सूर्यदेवताकचरुद्रव्यकयागेन ब्रह्मवर्चसं भावयेद् आग्नेयवदिति। एतद् अतिदेशवाक्यकल्पनमेव उपमानस्य प्रयोजनम्। अत्र एवं शब्दप्रमाणस्य उपमानप्रमाणस्य चर्चा कृता। तत्र शब्दप्रमाणस्य तार्किकसम्मतं लक्षणं किं, मीमांसकानां भाट्टानां सम्मतं लक्षणं किम् इत्यपि विचारितं। तत्र यद्यपि शब्दप्रमाणे तावत् तार्किकाणां मीमांसकानां मध्ये न कोऽपि भेदः, परन्तु
तार्किकाः एकपदार्थे अपरपदार्थस्य अन्वयः संसर्गमर्यादया एव भासते, अतः तदर्थं पदवृत्तिः नापेक्षते। अतः लक्षणयः वाक्यार्थबोधः इति न स्वीक्रियते। मीमांसकास्तु सर्वत्र शब्दभोज्यं वृत्त्यैकसाध्यं भवति, अतः वाक्यार्थबोधोऽपि वृत्त्यैव भवति इति मत्वा पदैः पदार्थज्ञाते सति लक्षणया वाक्यार्थबोधः भवति इति स्वीक्रियते। अतः अयमेव विशेषः। अन्यथा पदज्ञानं करणं द्वारं तत्र पदार्थधीः शाब्दबोधः परं तत्र शक्तिधीः सकारणी इत्यत्र मीमांसकानां न कोऽपि विरोधः। तत्र शाब्दानां दैविध्यमुक्तं, लौकिकशाब्दानां प्रामाण्यं वैदिकशाब्दानामपि प्रामाण्यं। गुरुमते तावत् लौकिकशब्दानां प्रामाण्यं न स्वीक्रियते, वैदिकशाब्दानामेव प्रामाण्यं। तत्र वैदिकशाब्दानां प्रामाण्यम् अपौरुषेय वाक्यत्वेनैव प्रामाण्यं, वेदानां नित्यत्वम् अपौरुषेयत्वं च प्रतिपादितं। तत्र तस्मिन् सन्दर्भे वेदवाक्यानि कानि सन्ति तेषां प्रकारः विचारितः। वेदवाक्यं पञ्चविधं: विधिः, मन्त्रः, नामधेयं, निषेधः, अर्थवादः। तत्र एकस्य कथम् अर्थवत्वम् इति प्रतिपादितं। तदनन्तरं शब्दप्रमाणस्य विचारस्य फलं वेदानां प्रामाण्यप्रतिपादने एव मीमांसकानाम् इत्यपि उक्तम्। उपमानप्रमाणस्य विचारः कृतः। उपमानस्य स्वरूपे एव न्यायमीमांसकयोर्मध्ये भेदः दृश्यते। नैयायिकैः उपमानस्य फलं शक्तिनिश्चयः इति अङ्गीक्रियते, परन्तु मीमांसकैः शक्तिनिश्चयः उपमानस्य फलं न भवति, तत्तु शब्दस्यैव फलं। मीमांसकानां शब्दस्य व्यापारः तावत्पर्यन्तं गच्छति शक्तिनिश्चयं यावत्। अत एव मीमांसकाः एतन्न्यायमतं खण्डयन्ति। तेन अयं तेषां लाभो भवति। स्वाध्यायो अध्येतव्या इति विधिनैव मीमांसाशास्त्रस्यापि प्रयुक्तिः सिद्ध्यति। तदर्थं प्रमाणान्तं नापेक्षते। स्वाध्यायोऽध्येतव्यः इति विधिः यद्यपि साक्षात् वेदाध्ययनस्यैव विधानं करोति, परन्तु तस्यैव तावत्पर्यन्तं व्यापारो भवति। अर्थज्ञानार्थं वेदाध्ययनस्य विहितत्वात् अर्थज्ञानञ्च मीमांसाशास्त्रज्ञानाधीनत्वात् मीमांसाशास्त्रस्यापि प्रयुक्तिः अनेनैव विधिना भवति। अतः उपमानस्य फलं शक्तिनिश्चयति चेत् तत् शब्दप्रमाणेनैव गतार्थं भवति। तदर्थम् उपमानं पृथक् प्रमाणमिति स्वीकार्यं न भवति। एतदर्थं मीमांसकैः उपमानस्य स्वरूपं किञ्चित् भिन्नं प्रकाश्यते। तन्मते तावत् गोसदृशो गवयः इति येन ज्ञातं तेन गवये साक्षात् कृते अयं गवयः गोसदृशः इति प्रत्यक्षेण ज्ञायते। एतज्ज्ञानं गवयनिष्ठगोसादस्य ज्ञानं करणं भवति। अनेन मदीया गौः असन्निकृष्टा गौः एतद् गवयसदृशी इति ज्ञानं भवति, तद् उपमिति इति अङ्गीक्रियते। एवम् उपमानस्य स्वीकारेण तेषाम् अयमेव लाभो भवति, प्रकृतिविकृतिभावनिश्चयः। वेदे प्रकृतियागः विकृतियागः इति यागानां दैविध्यम् उक्तम्। एतदेव मीमांसकानाम् उपमानप्रमाणस्य प्रयोजनम् इत्यपि अत्र विचारितम्। एवं संक्षेपेण शब्दप्रमाणस्य उपमानप्रमाणस्य संगतिनिर्देशपुरस्सरम् अत्र दिङ्मात्रम् उपवर्णितम् इत्युक्त्वा विरमामि। नमो नमः।